ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. ఓం నమో భగవతే వాసుదేవాయ. ఓం శ్రీకృష్ణాయ పరబ్రహ్మణే నమః. అత శ్రీమన్నారాయణీయం అష్టమం దశకం. అత ప్రళయవర్ణనం జగత్సృష్టి ప్రాకార వర్ణనం చ. एवं तावत् प्राकृत प्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत् एवाप्यवेदान् त्वत्तः सृष्टिं चक्रे पूर्वकल्पोपमानम्. सोऽयं चतुर्युगसहस्रमित्यान्यहानि तावन्मितास्तरजनिर्बहुशो निनाय निद्रात्यसौ त्वयनिलीयं समं स्वसृष्टै नैमित्तिकप्रलययामुहुरो तस्य रात्रिम्. अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्. प्राग्ब्रह्मकल्पजनुषां च परायशां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः. पञ्चाशताब्दमधुना स्ववयोद्धरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ. तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्. दीनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वजठरं समीयुः तदेदमेका नवमास विश्वम्. तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा. कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना. चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्रबोधयत्यां किल विश्वनाथ. विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददात दृष्टिम्. ततस्वदीया दयिनाभिरन्द्रा उदन्धुचितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्. निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्. तदेतदम्भोरुहकुड्मलन्ते कलेवरार्थोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः त्वधामभिद्वान्तमलन्त्यकृन्तत्. सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः. अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालय वास विष्णो. इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्राकारवर्णनं चेति अष्टमं दशकं समाप्तं. नारायणाखिलगुरो भगवन्नमस्ते. नारायणाखिलगुरो भगवन्नमस्ते. अथ नवमं दशकं जगत्सृष्टिवर्णनम्. स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधौ उदितमित्यनालोकयन् तदीक्षिण कुतूहलत्प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महानवविघूर्णितं कमलमेव तत्केवलम्
विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निःसहायो ह्यहम् कुतस्विविदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु डालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य प्रयस्य शतवत्सरन् किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रदीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सर दृढसमाधिबन्धोल्लसत्प्रबोध विशदीकृत सकलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तादृशा व्यथश्च परितुष्टदीर्भुजगभोगभो भागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयन् मणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसौत्कौस्तुभम् वपुस्थितै भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यो दृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णित सगुण भंहिमा पाहि माम् लभस्व भुवनत्रयीरचन दक्षितामक्षताम् गृहाणमधुनग्रहं कुरु तपश्च भूयो विदे भवत्व किल साधनी मयि च भक्तिरत्युत्कटे त्युदीर्य गिरमाधदा मुदितचेतसौ वेधसम् शतं कृततपास्ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपातसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्तितबलोत भवत्प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् तास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सस्पृष्ट्वा उद्धामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससज्जमनसा सनकं सनन्दम् भूया सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जुगृहुर्नवानि तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयताय च विभिन्नरूपं
रुद्रौ विदाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रनुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्गः सम्पूर्यमानभुवनत्रयभीतचेताः मा प्रजासृज तपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवतीरितात्मा तस्याथ सर्गऋषिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्वः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः सृजन्नत कर्तमञ्च वाणिं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु निनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजामृषितोऽभूत् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमतदेहमजो विभज्य स्त्रीपुंसभावमपजन्मनु तद्वदूभ्यम् ताभ्यम् च मानुषकुलानि विवर्धयं स्वं गोविन्दमारुत गोविन्दमारुतपुरेश निरुन्दिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपो हिरण्याक्षोत्पत्तिवर्णनम् च क्रमेण सर्गे परिवर्तमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेशा मनोज्ञनैश्रेयसकाननाथ्यैः अनेकवापी मणिमन्दिरैश्च अनूपमन्थं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्या भवद्रिदृक्षून् भवनौ विविक्षून् ध्वस्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्विति नेमतुस्तान् तदेतदज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षा खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गिर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावतपार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिन्नाम् उपेतमित्यात्तकृपण्यगादिः त्वदीयभृत्यावत काश्यपार्थौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य विवान्यौ हिरण्यपूर्वः कशिपुः खिलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्दा निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्षां सलिले निमज्य चचार गर्वात्
विनथन् गदावन् ततो जलेशा सदृशं भवन्तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेशा इति श्रीमन्नारायणीये सनकादिवो वैकुण्ठप्रवेशवर्णनम् सनकादिनौ वैकुण्ठप्रवेशवर्णनम् जय विजय शापवर्णनम् हिरण्यकशिपो हिरण्याक्षोत्पत्तिवर्णनम् चेति एकादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वादशं दशकं वराहावतारवर्णनं भूम्योद्धरणवर्णनं च स्वायम्भुवो मनुरतो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजास्पजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगौ व्यचिन्तयेत् आहा विभो जलमहन्यपिमं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्या नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रेतताविदमुदीक्ष भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनुभिः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किं भवेदजितस्य माया इत्थौ विचिन्तयति तातरिशैलमात्रः सद्यो भवन् किल जगद्धितघोरघोरम् तन्ते निनादमुपकन्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुबुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिनद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाग्मुखघोरगोनः तूर्णप्रदीर्णजलदः परिगूर्णदक्षा स्तोतृन्मुनीन् शिशिरयन्नवथेरितत्वम् अन्तर्जलन्तदनु सङ्कुलनक्रचक्रम् भ्राम्यात्तिमिङ्गलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेन रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलन्ते संवेशितां छटतिकूटकुटिर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् द्रंष्टाकुरेण वसुधा मदधाः सलीलम् अभ्युत्तरन्नदधरां दशनाग्रलग्नामुस्ताङ्कुराङ्कित इवादिकपेवरात्मा उद्धूतघोरसलिलाज्जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्योद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवत्वर्णनम् हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्गा परिमिते भवद्भक्तो गत्वा कपटपटुधि नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दंस्तव फलम् समायावी विष्णुर्हरति भवदीयौ वसुमती
प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः न तन्क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्रापद्धरनिधरमुद्यन्तमुदका अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं तितिसुतमवज्ञाय भगवन् महीन्द्रुष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविदौ गदापानौ दैत्ये त्वमपि हि गृहीतो न तगदः नियुद्धेन क्रीडन् खटकटरवो दुष्टवियता रणालोकौत्सुक्मान् रणालोकौत्सुक्मान्मिलति सुरसङ्ख्ये द्रुतममुम् निरुन्द्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मत्ते तं स्थिस्तव खलु गदायन्दिति भुवः गदाघातद्भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्वस्तन्तनुजकुल निर्मूलनचनम् महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमर्षि दैत्ये विसृजति त्वयि चिन्दन्त्येतत्करकलितचक्रप्रहरणा समारुष्टो मुष्ट्या सकलु वितुदं स्वां समतनो गलन्माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनिलवनिपातेन वितुते ततो मायाचक्रे विततगनरोषान्थमनसम् गरिष्ठाभिर्मिष्टुप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिश्लाघितहतिः तदा त्वामुद्धामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्मृतिभिरनुवर्णद्वरतनुम् क्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषि घृतम् चतुर्होतारोऽघ्रौ सुगपि वदने चोदर इडा ग्रहाजिह्वायन्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशे व्युपसदः मुनीन्द्रैरित्यादिस्तवनमुख वनमुखर्मैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारि मधुरिपो निरुन्द्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवदवर्णनं नाम त्रयोदशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुकन्निनाय समये खलु तत्र कर्धमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसोऽनिसर्गरम्यं भगवंस्त्वामयुतं समास्यसेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्तमाया स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चा स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या
गुणवत्या सुतया च देवहूत्या भवतीरित नारदोपदिष्टः समगात् कर्तममागतिप्रतीक्षम् मनुनोपहृतं च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्चन निर्वतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलौ नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमतव्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तुगिरा भवन्निषेवा निरतायमतदेव निजभर्तुगिरा भवन्निषेवा निरतायामथ देवहूत्यं कपिलस्त्वमजा यथा जननां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्धमे प्रसन्ने मतसर्वस्वमुपादिशञ्जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यान नाम चतुर्दशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मतिरह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपुरन्ते भक्तियोगस्तु सक्ति महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षि पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणैर्नैर्नाद्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनै साप्यपेया कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरूपा तैरासनाब्धैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरदिधोगप्रख्यचित्तानुवृत्तिः मयि सुरसरिदोगप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितात्तैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽभ्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयादिधार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्म तूदात्पतार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदतवैद्
इति सुविदता वेद्यां देव हे देवहूतिं कृतनुतिमनुगृह्य त्वन्गतो योगिसङ्गैः विमलमतिरथासौ भक्तियोगेन मुक्त्वा त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्वभक्ति इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।